रुदीर्णं दोषवर्जितं ज्ञेयं गम्यं गुरुंश्चापि नत्वा सूत्रार्थ उच्यते। गोविंद भाष्ये वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् इति उक्त्वा किं विदत्ते किमाचष्टे किमनोद्य विकल्पयेत् इत्यस्य हृदयं लोके नान्यो मद्वेद कश्चन मां विदत्ते अभिदत्ते मां विकल्प्य अपोह्यते हि अहम् इति वा श्रीमद्भागवते उक्तम् एतदुक्तं भवति इति तत्र पूर्वं कथितं। तस्य पुनः विवृतिः अस्माकं टीकायाम् उपलभ्यते। अतः तन्न पठितम् इति कृत्वा तस्य पठनं क्रियते। तत्तु इति टीकायां स एव इति सः विष्णुरेव वेदवेद्यः इत्यर्थः। वेदैश्च सर्वैरहमेव वेद्यः इति वर्तते। कुत्र वर्तते इदं वाक्यम् इति प्रश्ने श्रीगीतासु इति उत्तरं दत्तम्। वेदान्तकृद्वेदविदेव चाहम् इति वर्तते। वेदान्तकृत् इत्यस्य अर्थः कः इति इत्यस्य अर्थः वेदार्थनिश्चायकः इत्यर्थः इति अत्र लिखितम्। अर्थात् उपनिषदां वेदान्त इति नामधेयं वर्तते। वेदान्त इत्यस्य अर्थः कः इति मध्वाचार्यैः गीताभाष्ये एव अयमर्थः प्रकटितो वर्तते। तत्र उच्यते वेदांत शब्दस्य वेदानाम् अन्ते उपस्थिताः उपनिषदः अतः वेदान्ताः इत्युच्यन्ते इति उत्तरं न वक्तव्यम्। कुतः न वक्तव्यम्? यतः अस्माभिरेव उच्यते अनन्ता वै वेदाः इति अस्माभिरुच्यते। काचित् प्रसिद्धोक्तिर्वर्तते। अपि च वेदानाम् आनन्त्यं वर्तते एव। एवञ्च वेदानाम् आनन्त्यात् वेदान्त इति शब्दस्य वेदानाम् अन्ते विद्यमानाः उपनिषदः इति वेदानाम् अन्त्यं कथं वक्तुं शक्यते? अनन्ता वै वेदाः इति उक्तं किल इति प्रश्नः भवति। अतः वेदान्त इति शब्दस्य अर्थः कः इति चेत् अन्तशब्दस्य निर्णयः इत्यर्थः। एवञ्च वेदान्त शब्दस्य अर्थः कः? वेदानाम् अर्थात् वेदार्थानाम् अन्तः निर्णयः यत्र क्रियते स तु वेदान्त शब्देन उच्यते इत्यर्थः। अतः अत्र लिखितं वेदान्तकृत् वेदार्थ निश्चायकः इति। वेदान्तकृत् वेदविदेव चाहम् इति वर्तते। वेदान्तकृत् इत्यस्य वेदार्थ निश्चायकः अहमेव इति कृष्णः वदति। कृष्णः वदति इत्यस्य अयं श्लोकः केन लिखितः? अयं श्लोकः महाभारते वर्तते, गीतायां वर्तते, महाभारते वर्तते, गीता पुनः। एवञ्च महाभारतस्य कर्ता कः? वेदव्यासः। अतः वेदार्थनिश्चायकः कः भवति? वेदव्यासः। अतः वेदान्तकृत् इत्यस्य वेदार्थनिश्चायकः वेदार्थनिश्चायक ब्रह्मसूत्राणि चकार। अत एव वेदार्थनिश्चायको भवति वेदव्यासः। वेदव्यासोऽपि कृष्णः एव। व्यास इति नामधेयम्। व्यस्यति विभजति इति वेदव्यासः। वेदान् व्यस्यति विभजति इति वेदव्यासः। अतः वेदविभागकर्ता वर्तते इति कृत्वा वेदव्यास इति नामधेयम्। बदरीक्षेत्रे वसति इति बादरायणः। एवं सत्यवती सूनुः द्वैपायनः इत्यादि नामानि उल्लसन्ति वेदव्यासस्य। वेदव्यासस्य नाम किं? कृष्ण इति नामधेयम्। एवञ्च अस्माकं कृष्णद्वयम् उपलभ्यते।
एकः यादवकृष्णः अपरः वासिष्ठकृष्णः अतएव तत्र उच्यते वासिष्ठकृष्ण मम देहि करावलम्बम् इति। वासिष्ठकृष्णः कः? वसिष्ठगोत्रोत्पन्नः, वसिष्ठस्य पुत्रः शक्तिः, शक्तेः पुत्रः पराशरः, पराशरस्य पुत्रः वेदव्यासः। अतः वासिष्ठकृष्णः भवति वेदव्यासः। स एव वेदार्थनिश्चायकः। वेदार्थनिश्चयकब्रह्मसूत्राणि चकार। अत एव वेदार्थनिश्चायको भवति वेदव्यासः इत्यर्थः। अपि च अन्तशब्दस्य निर्णयः इत्यर्थः यत्र कुत्रापि उक्तं वा मध्वाचार्यैः अयमर्थः प्रकटितः। कुत्र इति चेत् नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः अनयोस्तत्त्वदर्शिभिः इति श्लोकः वर्तते। तत्र असतः भावः न विद्यते, सतः अभावः न विद्यते। तस्य श्लोकस्य अर्थः इदानीं मास्तु। उभयोरपि दृष्टोऽन्तः, उभयोरपि अन्तः दृष्टः इति तत्र उक्तम्। अन्तः नाम उभयोरपि निर्णयः, अन्तः निर्णयः अस्माभिः दृष्टस्तु दृष्ट एव इति तत्र अन्तशब्दस्य निर्णयार्थकः इति मध्वाचार्यैः तत्र उक्तम्। अत एव राघवेन्द्रस्वामिभिरपि गीताविवृत्तौ अन्तः निर्णयः इत्यर्थः स्वीकृतो वर्तते। अतः अन्तशब्दस्य निर्णयः इत्यर्थो वर्तते। अत एव अत्रापि वेदान्त इति शब्दस्य वेदानाम् अन्तः निर्णयः यस्मात् भवति सः वेदान्तः भवति। वेदान्त उपनिषदां वेदान्त इति नामधेयं वर्तते, परन्तु मुख्यतः वेदान्तशब्दस्य वेदान्तशब्देन ब्रह्मसूत्राणि उच्यन्ते। यतः उपनिषदपि वेदेषु अन्तर्भूतः। अतः उपनिषदर्थनिर्णायकत्वं ब्रह्मसूत्राणां वर्तते। अतः वेदान्तशब्देन कः गृहीतव्यः? ब्रह्मसूत्राणि। ब्रह्मसूत्राणां वेदान्तनिर्णायकत्वं वर्तते। अतः वेदान्तकृत् ब्रह्म वेदार्थनिर्णायकब्रह्मसूत्राणां कर्ता भवति वेदव्यासः। अतः वेदान्तकृत्। वेदव्यासस्य कृष्णस्य च अभेदः। वेदव्यासोऽपि भगवतः श्रीनारायणस्य अवतारः इति निश्चितो वर्तते। तदेव अत्रापि एतैरपि स एव विषयः अत्र उभयोरपि दृष्टोऽन्तः इत्यादौ इति अत एव लिखितम्। उभयोरपि दृष्टोऽन्तस्तनयोस्तत्त्वदर्शिभिः इति इत्यादौ अन्तशब्दस्य निश्चयार्थत्वप्रत्ययात् इति वर्तते। तत्र अन्तशब्दस्य निश्चयः इति अर्थः तत्र लिखितो वर्तते। अतः वेदान्तकृत् इत्यस्य वेदार्थनिश्चायकः भवति कृष्णः, अर्थात् वेदव्यासः इत्यर्थः। एतादृशः अर्थः अस्माभिः एवं स्वीकरणीयः। अपि च अयं विषयः मया वक्तव्यमासीत् पूर्वमेव। अत्र किं वर्तते, पूर्वस्मिन् पुटे 96 पेज् मध्ये अत्र मया तु अयमर्थः पूर्वमेव उक्तः। तत्र ये च केचन शब्दास्तत्र जीवेशपराः इव दृश्यन्ते ते विकलयज्ञाङ्गभूत कर्तृदेवतासमर्पणेन तत्रैव पर्यवस्यन्ति इत्यवोचाम। एवं प्राप्ते इति अवतरणिकाभाष्यस्य टीकाया वर्तते। तस्यां टीकायाम् अन्तिमपङ्क्तिः एवं वर्तते। जीवेशपरा इव दृश्यन्ते ते विकलयज्ञाङ्गभूत कर्तृदेवतासमर्पणेन इति वर्तते। तथा पदच्छेदः न, किन्तु इव दृश्यन्ते ते अविकलयज्ञाङ्गभूत कर्तृदेवतासमर्पणेन तत्रैव पर्यवस्यन्ति इति अवोचाम।
इत्यर्थः। वेद अविकल यज्ञ, अविकल यज्ञस्य अंगभूतः भवति कर्ता अर्थात् यजमानः, अपि च देवता भवति। यज्ञस्य द्वे रूपे द्रव्यं देवता च इति वर्तते, अतः यज्ञाङ्गभूतः देवः भवति, कर्ता भवति, यजमानोऽपि भवति इति अस्माभिः ज्ञातव्यम्। एतत् अतः तत्र ते सर्वैः विकलयज्ञाङ्ग इत्येव पठन्ति, तथा मास्तु। यतः अवतरणिका भाष्यस्य या टीका वर्तते, अकस्मात् दृष्टवान् अहं हिंदी टीकायामपि तथैव तैः लिखितं वर्तते। किं लिखितं वर्तते? अंतिमपंक्तिः तत्र वे सब त्रुटिपूर्ण विफल यज्ञ के अंगभूत कर्ता और देवता को सूचित करके उनके ही तात्पर्य में प्रवेश हो जाते हैं। ऐसा है, ये नहीं है, ये अच्छा नहीं है। अतएव तथैव पठितं तैः विकलयज्ञाङ्ग इति नास्ति, अविकलयज्ञाङ्ग इति पठनीयम्। अतः तत्र अनुवादः ये सब त्रुटिपूर्ण यज्ञ के, न त्रुटिपूर्ण न विफल यज्ञ के, ऐसा न। इसका मतलब है ये अविकल यज्ञ, पूर्ण यज्ञ, ज्योतिष्टोमेन स्वर्ग कामो यजेता इत्यादि पूर्ण रूपेण यज्ञस्य स्वरूपं यत्र उक्तं वर्तते, तत्र देवतावाचकत्वेन यजमानवाचकत्वेन तत्र नामधेयानां निर्देशो भवति इति अयमर्थः स्वीकरणीयः। अतः तत्र हिंदी अनुवादेपि त्रुटिरेव वर्तते, तत् ज्ञातव्यम्। अतः अंडरलाइन कृत्वा तस्य समीकरणं कर्तव्यम्। त्रुटिपूर्ण इति न, विफल इत्यपि अर्थः लिखितः न तन्भवति। अतः अत्रापि उभयोरपि दृष्टोऽन्तः इत्यादो अन्तशब्दस्य निश्चयार्थत्व प्रत्ययात्। अनन्तरं भागवते इदं वाक्यं श्रूयते अस्माकं। भागवते किम् उक्तम् इति चेत् तत्र भाष्ये उक्तं किं विदत्ते किम् आचष्टे किमनूद्य विकल्पयेत् इत्यस्या हृदयं लोके नान्यो मद्वेद कश्चन मां विदत्ते अविदत्ते मां विकल्प्य अपोह्यते इति हि अपोह्यते हि अहम् इति श्रीमद्भागवते 11 स्कन्धे उक्तम्। तत्र तस्य अर्थः कः इति न ज्ञायते इति दृष्ट्या टीकायां स्फुटीकृतम्। तत्र तदुच्यते किम् इति भागवते कर्मकाण्डे विधिवाक्यैः किं विदत्ते इत्यर्थः। किं विदत्ते इत्यत्र विधिवाक्यैः किं विदत्ते, देवताकाण्डे पुनः मन्त्रवाक्यैः किम् आचष्टे अर्थात् किं प्रकाशयति इत्यर्थः। ज्ञानकाण्डे प्रतिषेधाय किम् अनूद्य विकल्पयेत्, प्रतिषेधार्थं तत् अनूद्य विकल्पयेत् इति अर्थः अन्यैः स्वीकृतः, तथा उच्यते। अर्थात् वेदे भागत्रयं कल्प्यते। तत्र कर्मकाण्डः, देवताकाण्डः, ज्ञानकाण्डः इति। ज्ञानकाण्डत्वम् उपनिषदां, कर्मकाण्डत्वं पूर्वमीमांसाशास्त्रस्य, देवताकाण्डः इति अन्यः काण्डः अथवा काण्डं भवति। काण्डः काण्डम् इति उभयत्रापि शब्दप्रयोगः दृश्यते। देवताकाण्डे पुनः मन्त्राश्च उपलभ्यन्ते, तत्र मन्त्रवाक्यैः किं प्रकाशयति। ज्ञानकाण्डे अद्वैतिभिः एवम् उच्यते, ज्ञानकाण्डे प्रतिषेधाय किम् अनूद्य विकल्पयेत् इति वर्तते। ज्ञानकाण्डे तत्र उत्तरत्र प्रतिषेधं कर्तुं पञ्चमहावाक्यैः प्रतिषेधं कर्तुं ज्ञानकाण्डेऽपि अन्यैः वाक्यैः भगवतः स्वरूपं प्रतिपाद्यते। तत् सत्यमिति न भाव्यं, यतः तदनूद्य उत्तरोत्तर तस्य खण्डनार्थम् एवम् अनुवादः कृतः इति यथा वर्तते। अतः तत्र उक्तं किम् अनूद्य विकल्पयेत् इति विकल्प्य
अस्याः वेदवाण्याः अस्याः हृदयं स्वयम् आहा तत्र अस्याः इति वर्तते तत्र किं किं विदत्ते इत्यस्य कर्मकाण्डे किं विदत्ते किम् आचष्टे देवताकाण्डे किं प्रकाशयति किम् अनूद्य विकल्पयेत् प्रच्छेदार्थम् अनूद्य किं विकल्पयेत् किम् उच्यते इत्यस्या हृदयं लोके नान्यो मद्वेद कश्चन इति अस्याः इत्यस्य वेदस्य श्रुतेः हृदयं लोके नान्यो मद्वेद कश्चन इत्यस्य अर्थः कः नान्यः इत्यस्य मत् इति शब्दस्य अत्र अन्वयः मदन्यः इत्यर्थः मदन्यः लोके कश्चन न वेद अहं सर्वम् एतत् सर्वं जानामि मदन्यः कश्चन अस्याः हृदयं श्रुतेः हृदयं न वेद इति उक्त्वा अनन्तरं स्वयं भगवानेव वदति मां विदत्ते माम् अभिदत्ते मां विकल्प्य अपोह्यते हि अहम् इति उत्तरं दत्तवान् अस्य अर्थः कः मां विदत्ते इत्यस्य अर्थः कः मां विदत्ते इत्यस्य अत्रैव अस्याः हृदयं स्वयम् आह माम् इत्यस्य यज्ञरूपं मां विदत्ते विधिवाक्यैः यज्ञः विधीयते वा न वा यज्ञः विधीयते अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यपि वाक्यं वर्तते अग्निहोत्रं जुहोति इति वाक्यं वर्तते अनेन वाक्येन किं विधत्ते किं विधीयते यज्ञः विधीयते परन्तु तदेव उच्यते मां विदत्ते इति भगवान् उवाच मां विदत्ते इत्यस्य अर्थः कः यज्ञरूपं मां विदत्ते इत्यर्थः अहमेव यज्ञस्वरूपः कः भगवान् कृष्णः वदति भगवद्गीतायां 9मे अध्याये साक्षात् भगवान् श्रीकृष्णः एतद्वदति अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् इति वदति सः अहं क्रतुः अहं यज्ञः स्वदाहम् अहमौषधम् इति स्वयं श्रीकृष्णः उवाच अतः क्रतुः कः क्रतुः नाम यज्ञविशेषः अयं ज्योतिष्ठोमादि यज्ञविशेषः अहं क्रतुः अहमेव दीक्षादि तत्र अवभृतान्त कर्मकलापाः ये सन्ति ज्योतिष्ठोमादयः अपि तत्र क्रतुशब्देन उक्ताः तत्सर्वम् अहमेव इति कृष्णः वदति अनन्तरं पुनः अहं क्रतुः अहं यज्ञः ज्योतिष्ठोमादिः यज्ञः अत्र सामान्यविशेषभावेन उभयो निर्देशः क्रतुशब्दस्यापि यज्ञः इत्येव अर्थः यज्ञशब्दस्यापि यज्ञ इत्येव अर्थः एवञ्च सामान्यहोमः विशेषहोमः इति दृष्ट्या अत्र क्रतुशब्दस्य सामान्यहोमः इति कृत्वा यज्ञशब्दस्य च विशेषहोमः इति अस्माभिः भाव्यम् कुरुपाण्डवन्यायेन इति उच्यते कुरुपाण्डवन्यायः पाण्डवाः अपि कुरवः एव कुरुवंशे समुत्पन्नाः पाण्डवाः अपि परन्तु कुरुपाण्डवन्यायेन इति कुरुपाण्डवाः इति उक्तिर्वर्तते एवञ्च कौरवेषु मध्ये पाण्डवाः अपि कौरवाः एव कुरु गोत्रे तत्र कुरुवंशे समुत्पन्नाः अथापि विशेषरूपेण पाण्डवाः इति उल्लेखः क्रियते तद्वदेव सामान्यभावेन कौरवा इति शब्देन दुर्योधनादयः उच्यन्ते एवञ्च सामान्यविशेषभावेन कुरुपाण्डवन्यायेन अत्रापि क्रतुशब्दस्य सामान्ययागः यज्ञशब्दस्य विशेषयागः इत्यर्थः तत्सर्वं कः इति चेत् कृष्णः वदति अहं क्रतुः अहं यज्ञः स्वदा अहम् औषधम् मन्त्रः अहमेव आज्यम् अहमग्निः अहं हुतम् इति सर्वम् अहमेव इति
नवमे अध्याये श्रीकृष्णः स्वयम् उवाच। अतः अत्र उच्यते मां विदत्ते। तत्र यज्ञः विदत्ते किल विधिवाक्यैः इति चेत् अहं मां विदत्ते, यज्ञो नाम कः, अहमेव यज्ञः इति कृष्णः वदति। अतः मां विदत्ते, यज्ञरूपं यज्ञस्वरूपं मां विदत्ते इत्यर्थः। तदेव अत्र लिखितं, मां यज्ञरूपं मां विदत्ते इत्यर्थः। एवञ्च यज्ञस्वरूपत्वं भगवतः कथम्? यज्ञस्वरूपत्वं भगवतः कथं भवति इति चेत् पूर्वमुक्तं रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः इति भगवद्गीतायामेव एवम् उक्तं वर्तते। अतः तत्र कृत्वादेः कर्तृत्वादि नियामकत्वं नियन्तृत्वं कुत्र वर्तते? भगवति कृष्णे वर्तते। क्रतूनां यज्ञानां नियन्ता कः? भगवान् श्रीकृष्णः। अतः यज्ञनियन्तृत्वं भगवति वर्तते। यः यस्य नियन्ता भवति सः तत्शब्देन उच्यते। अतः यज्ञनियन्तृत्वं नियन्तृत्वं भगवति वर्तते इति कृत्वा भगवतः यज्ञशब्देन उल्लेखः इति वक्तुं शक्यते इति। तथा अत्र अर्थः अस्माभिः परिग्रहणीयः। अपि च श्रीमदाचार्यैः छान्दोग्यादि उपनिषदि तत्र अन्यदपि तत्र यज्ञः इति भगवतः नामधेयं कुतः भवति इति चेत् यज्ञः इत्यत्र यत् ज्ञः इति वर्तते। ज्ञः इत्यस्य विग्रहवाक्यं कथं? जानाति इति ज्ञः। यः सर्वं जानाति सः ज्ञः भवति। यत् यत् इत्यस्य प्रपञ्चे यद्यदस्ति तत्सर्वं जानाति इति यज्ञः साक्षात् भगवान् श्रीहरिः श्रीकृष्णः विष्णुः। अतः यज्ञशब्दार्थः विष्णुः एव इति यौगिकदृष्ट्यापि यज्ञशब्दस्य अर्थः विष्णुः इत्युच्यते। एवमेव तत्र स्वयमपि सर्वमपि तत्रैव उच्यते। अतः तज्जानाति इति यज्ञनामा भगवान् श्रीकृष्णः इति तत्र छान्दोग्योपनिषदि नामनिर्वचनप्रसङ्गे भाष्ये एतत् सर्वम् उक्तं वर्तते। अपि च स्वधा इति वर्तते। स्वधा इत्यस्य किम्? स्वं स्वं नाम आत्मानं धत्ते इति स्वधा। एवञ्च स्वधा शब्दस्य अर्थः कः? भगवान् हरिरेव कृष्णः एव। अतः अहं कर्तुरहं यज्ञः स्वदाहमहमौषधं स्वधा इति स्वं स्वम् आत्मानम् अथवा स्वः स्वः इत्यस्य स्वर्गः इत्यर्थः। स्वं स्वर्गं धत्ते धारयति। यतः त्रिधामा इत्युच्यते भगवतः। लोकत्रयं स एव धारयति इति कृत्वा त्रिधामा इति भगवतः विष्णोः नामधेयं भवति। तद्वदेव स्वः नाम स्वर्गः, स्वं नाम स्वर्गं, धत्ते इति स्वधा। एवञ्च स्वर्गधारकत्वं वर्तते इति स्वधा। अथवा स्वत्वं यदस्माकं वर्तते तस्य धारको भवति भगवान्। अतः स्वधा इत्यर्थः भवति। एवं क्रमेण सर्वेषां शब्दानाम् अर्थो भवति भगवान् हरिरेव। अपि च तत्तन्नियन्त्रक नियामकत्वेन तत्र तस्य शब्दस्य व्युत्पत्तिर्वर्तते इति कृत्वा अनेन शब्देन स एव उच्यते इत्यपि वक्तुं यददीनं यतः सर्वं तत्तदित्येव उच्यते इति न्यायो वर्तते। यतः पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् इति पुरुषसूक्ते उक्तं। पुरुषमेव इदं सर्वम् इत्युक्तं। पुरुष एव इदं सर्वं, पुरुषः एव इदं सर्वम्, इदं सर्वं पुरुष एव साक्षात् श्रीनारायणः एव। इदं न विश्वम्, इदं सर्वं विश्वं नारायणः इति एतत् कथम् उच्यते भोः? चरात्मकम् इदं विश्वं भवति। एवञ्च जडात्मकत्वं किं भगवतः वर्तते वा? नाङ्गीक्रियते। चेतनात्मकत्वम् अङ्गीक्रियते वा? जीवस्य च भगवतश्च अभेदः अङ्गीक्रियते वा? नाङ्गीक्रियते।
एवञ्च पुरुष एव इदं सर्वम् इति कथम् उच्यते इति प्रश्ने तत्र इदमुक्तम् यददीनं यतः सर्वं तत्तदित्येव वण्यते इति न्यायः वर्तते। यददीनं यतः सर्वं सर्वम् अपि विश्वं भगवदधीनं वर्तते इति कृत्वा तत्तदित्येव उच्यते, तत् भगवानेव इति वक्तुं शक्यते। एवञ्च तयोर्मध्ये अभेदः सम्बन्धः इति नार्थः, किन्तु तदधीनत्वात् तदित्येव मन्यते इति वर्तते। अत एव तद्वदेव अयमपि न्यायः वर्तते। यः यस्य पूर्णरूपेण नियन्ता भवति सः तदित्येव उच्यते। अतः यज्ञनियन्तृत्वं कुत्र वर्तते? भगवति वर्तते। अतः सः यज्ञनामको भवति। अतः मां विदत्ते इत्यस्य मां यज्ञरूपं विदत्ते तत्र विधीयते इत्यर्थः। तत्तदेवतारूपं माम् अविदत्ते प्रकाशयति। तत्र देवतारूपत्वेन मामेव तत्र देवताकाण्डे मन्त्रैः अहमेव तत्र प्रकाशितः अस्मि इति कृष्णः वदति। अपि च यश्च प्रधानमहदादिप्रपञ्चजातं सर्गे विकल्प्य पृथक् निरूप्य पुनः प्रतिसर्गे मद्रुतोपदाम् आपाद्य पृथक् भावः तस्य अपोह्यते। मां विदत्ते अविदत्ते मां विकल्प्य अपोह्य हि अहम् इति उक्तं। तत्र अस्य अर्थः कः इति चेत् तदेव उच्यते यश्च महदादि प्रधान महदादि प्रपञ्चजातं सर्गे विकल्प्य, अर्थात् भगवान् किं करोति? सर्गे, सर्गे नाम सृष्टिकाले इत्यर्थः। सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणम् इति वर्तते। अस्माभिः पुराणं दशलक्षणम् इति भागवते उक्तम्। द्विधा पुराणं दशलक्षणम् इति अस्माभिः द्वितीयस्कन्धस्य आरम्भे एव एतत् सर्वम् उच्यते। परन्तु प्रसिद्धिः एवं वर्तते, सर्गश्च प्रसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणम् इत्यपि तत्सर्वं पञ्चसु तत्र अन्तर्भाव्य पुराणं पञ्चलक्षणम् इत्यपि उच्यते। तत्र सर्गः सर्गः प्रतिसर्गश्च वंशः मन्वन्तरञ्च इत्यादिकं वर्तते। एवञ्च पुराणेषु किं किम् उच्यते इत्यत्र सर्गः इत्यस्य किं? सृष्टिः इत्यर्थः। सृष्टिः इत्यस्य ब्रह्माण्डमध्ये सृष्टिः भवति। ब्रह्माण्डसृष्ट्यनन्तरम् अवान्तरसृष्टिः भवति। अवान्तरसृष्टेः प्रतिसर्गः इत्युच्यते। एवञ्च तदेव उच्यते यश्च प्रधानमहदादिप्रपञ्चजातं सर्गे विकल्प्य पृथङ् निरूप्य इत्यर्थः। अर्थात् प्रकृतिः वर्तते, त्रिगुणाः वर्तन्ते, सत्त्वगुण रजोगुण तमोगुणाः भवन्ति। तेषां तत् प्रकृतिमध्ये वर्तते। प्रकृतेर्महान् प्रकृतिसकाशात् महत्तत्त्वं जायते। इदं महत्तत्त्वम् इति यत्तत्त्वं वर्तते तत्तत्त्वं ब्रह्मणः शरीररूपं भवति। तस्मात् महत्तत्त्वात् अहङ्कारतत्त्वं जायते। अहङ्कारतत्त्वं पुनः रुद्रस्य शिवस्य शरीररूपं भवति इति भागवते उक्तम्। एवञ्च अहङ्कारतत्त्वं जायते। अहङ्कारतत्त्वे पुनः तत्र वैकारिकः तैजसः तामसः इति भागत्रयं भवति। इत्युक्त्वा वैकारिक अहङ्कारतत्त्वेन किं किं जायते इत्यादिकं दश इन्द्रियाणि जायन्ते। मनस्तु सात्विक अहङ्कारात् जायते। तामसिक अहङ्कारात् रूपरसगन्धशब्दस्पर्शाः इति पञ्चतन्मात्राणाम् उत्पत्तिः। पञ्चतन्मात्रेभ्यः पृथिव्यप्तेजो वायु आकाशकाल इति पृथिव्यप्तेजो वायु आकाश इति पञ्चभूतानाम् उत्पत्तिः।
इति रूपेण तत्र तदेव उच्यते यश्च प्रधान महत् महत् अहङ्कारतत्त्वम् इत्यादि प्रपञ्चजातम् सर्गे विकल्प्य यः साक्षात् भगवानेव तत्र ब्रह्माण्डमध्ये एतद् विकल्प्य विकल्प इत्यस्य पृथङ् निरूप्य अथवा सृष्टिं विदाय इत्यर्थः पुनः प्रतिसर्गे अर्थात् अवान्तर सर्ग मध्ये पुनः मद्रूपदाम् आपाद्य तत्सर्वस्यापि पदार्थस्य मद्रूपत्वं तत्र उच्यते पृथग्भावः तस्य अपोह्यते इत्यस्य अर्थः कः पृथग्भावः अपोह्यते मद्रूपदाम् आपाद्य इत्यस्य अर्थः कः मद्रूपदां नाम तदेव उक्तं मया पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं तत्र पुरुषसूक्तेऽपि एतदेव उक्तं वर्तते ब्राह्मणोऽस्य मघवासीत् बाहुराजन्यकृतः भूरूतस्य यद्वैश्य पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत मुखादिन्द्यश्च अग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्योः समावर्तत पद्भ्यां भूमिर्दिशश्रोत्र तदा लोकाम् आकल्पयन् इति भगवतः एव सृष्टिः पुरुषसूक्ते यदुक्तं तदेव स्वीकृत्य भागवतेऽपि एवमेव क्रमेण सर्वमपि सृष्टिकर्मः तत्र उक्तः एवञ्च तत्र पृथङ् निरूप्य अनन्तरं मद्रूपताम् आपाद्य अस्य अर्थः कः सर्वमपि यद्यद् सृष्टं वर्तते जगत् तत्सर्वमपि भगवद्रूपत्वं नाम पुरुष एवेदं सर्वम् इति यथा उच्यते तत्सर्वं भगवदधीनम् इति आपाद्य पृथग्भावः तस्य अपोह्यते तस्य पृथग्भावत्वं प्रत्येकरूपेण स्वतन्त्रतया तेषाम् अस्तित्वम् अपोह्यते निराक्रियते स्वतन्त्ररूपेण तेषां पदार्थानाम् अस्तित्वं नास्ति इति भागवते एव तदपोह्यते द्वितीयस्कन्धे तत्र पञ्चमाध्याये षष्ठाध्याये एतत् सर्वं निरूपितं वर्तते द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया इति वर्तते द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया भगवदुपेक्षया एतत् सर्वं न भवन्त्येव एतत् सर्वं न भवति अतः द्रव्यं कर्म च कालश्च स्वभावः जीवः एतत् सर्वम् अपि भगवदधीनं भगवदायत्तम् अतः तस्य स्वातन्त्र्यं नास्ति इति पृथग्भावस्तस्य अपोह्यते अतः तस्य स्वतन्त्रेण अस्तित्वं निराक्रियते अतः तत्सर्वम् अपोह्यते हि अहम् इति उक्तम् अहं नाम तत्सर्वम् अहमेव अर्थात् सर्वम् अहमेव इत्यस्य अर्थः कः मया उक्तम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् मन्त्रोऽहम् अहमेव आज्यम् अहम् अग्निः अहम् हुतम् इति श्रीकृष्णः सर्वम् अहमेव इति वदति किल तदेव अयमेव अभिप्रायः तत्रापि तत्सर्वम् अहमेव अर्थात् समस्तवस्तुजातं प्रपञ्चे विद्यमानं समस्तवस्तुजातम् अहमेव इत्यस्य सर्वं मदधीनमेव इत्यर्थः न पुनः अत्रैव लिखितं किल भाष्यटीकायामेव लिखितं वर्तते सर्वम् अहमेव इति एवञ्च सर्वस्य च भगवतश्च किम् अभेदः उच्यते वा इति चेत् नैव अभेदः उच्यते अहमेव इत्यस्य सर्वं मदधीनम् अतः अहमेव इति प्रयोगः तदेव पुनः वदामि यदधीनं यतः सर्वं तत्तदित्येव भण्यते इति न्यायः वर्तते भगवदधीनत्वात् तद्भगवत्स्वरूपम् इत्येव शास्त्रेषु प्रतिपाद्यते इति नियमो वर्तते अतः इति अहम् इति तत्सर्वम् अहमेव अहमेव इत्यस्य अर्थः कः
इति अस्माकं ज्ञानं भवेत् इति दृष्ट्या टीकायां तदपि तैरेव लिखितं शक्तिमतो मम एतद्रूपत्वात् इति। अहमेव शक्तिमान् अर्थात् स्वातंत्र्य रूप शक्ति ही मयि वर्तते अतएव मदधीनत्वं सर्वत्रापि वर्तते अतएव मम एतद्रूपत्वात् इति लिखितम्। एतद्रूपत्वं कुत्र वर्तते मयि एव वर्तते अर्थात् शक्तिः कुत्र वर्तते सामर्थ्यं स्वातन्त्र्यं कुत्र वर्तते मयि वर्तते मयैव एतद् जगत् सृष्टम् अतएव मदधीनम् एतत् सर्वं यथा तत्र विष्णुसहस्रनाम पठनात् पूर्वं श्लोकः यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततम् इत्यपि गीतायां वर्तते तत्रापि उक्तं वर्तते सर्वत्रापि एतदेव उच्यते सर्वमपि भगवदधीनं यतः भगवता सृष्टम् इदं जगत् इति तदेव अत्रापि उक्तम् शक्तिमतो मम एतद्रूपत्वम् इति तेषाम् इति तत्र भाष्ये वर्तते तस्य अर्थः कः वेदानाम् इत्यर्थः तेषु इत्यस्य अर्थः कः वेदेषु इत्यर्थः तत्र तेषु वेदेषु उत्पन्नप्रीतेः एतद् उच्यते तत्र किम् उच्यते एतद् अस्माभिः नोक्तम् तदुच्यते ब्रह्मणे अपोह्याहम् एतदुक्तं भवति इति दृष्ट्या साक्षात् परम्पराभ्यां वेदाः ब्रह्मणि वर्तन्ते तत्र स्वरूपगुणनिरूपणेन ज्ञानकाण्डे साक्षात् कर्मकाण्डे तु ज्ञानाङ्गभूत कर्म प्रतिपादनेन परम्परया इति मन्यन्ते अस्य अर्थः मया कथितः तन्तु औपनिषदं पुरुषं पृच्छामि तमेतं वेदानुवचनेन ब्राह्मणा विविदशन्ति इत्यादि श्रवणात् वृष्टि पुत्र स्वर्गादि फलकर्म विधायिता तु तेषां रुच्युत्पादनार्थैव इति वर्तते अत्र तेषाम् इति वर्तते तस्य अर्थः तेषां नाम वेदानाम् इत्यर्थः अत्र पूर्वपक्षिभिः अयं प्रश्नः अस्माकम् उपरि प्रक्षिप्तः कः प्रश्नः तत्र आक्षिप्तः वर्तते इति चेत् कारीर्या यजेत वृष्टिकामः पुत्रकामेष्ट्या पुत्रकामो यजेत स्वर्गकामो ज्योतिष्टोमेन यजेत इति वाक्यम् उपलभ्यते अतः तस्य अर्थः कः तत्र सर्वत्रापि यागः एव विधीयते अतः भगवत्स्वरूपत्वं कथं तेषां वेदवाक्यानाम् इति प्रश्नः तत्र उपस्थापितः अतः तत्र उच्यते तेषां वाक्यानां कथनं वा कुतः तत्र यागः विधीयते वा न वा विधीयते तदेव उच्यते अत्र वृष्टि पुत्र स्वर्गादि फल कर्म विधायित वृष्टि कारीर्यायेत वृष्टिकामः पुत्रकामेष्ट्यायेत पुत्रकामः ज्योतिष्टोमेन यजेत स्वर्गकामः इत्यादि फल कर्म विधायिता तु कर्म विधायकत्वं पुनः तेषां वेदानां कुतः सर्वत्रापि भगवत्स्वरूपमेव प्रतिपादनीयं स्यात् एतत् सर्वं कुतः उक्तम् इति चेत् रुच्युत्पादनार्थैव इति लिखितम् वेदेषु रुचेः अभिरुचेः इष्टत्वस्य उत्पादनार्थम् एतानि वाक्यानि तत्र समागतानि कारीर्या यजेत वृष्टिकामः तत् अत्र विलिख्यते कथं रुचिः उत्पद्यते अस्माकम् इति तेषु वेदेषु तत्र किं भवति तत्र कारीर्या यजेत वृष्टिकामः इति वर्तते समीचीनरूपेण कारीरी इत्याख्यं यागं करोति कश्चन पुरुषः वृष्टिः भवति पुत्रकामः पुत्रेष्ट्या यजेत इति वर्तते दशरथमहाराजः इदानीं पुत्रेष्टिकामं कृतवान् वर्तते अतः 4 पुत्राः तस्य समुत्पन्नाः इति रामायणे श्रूयते एवञ्च एतत् सर्वं यः करोति तस्य फललाभः भवति फले लब्धे सति किं भवति वेदेषु उत्पन्न प्रीतेः एवञ्च वेदेषु प्रीतिः पुरुषाणाम् उत्पत्तिर्भवति अनन्तरं वेदार्थान् विचारयतः
जनस्य तदेव उच्यते। तदानीं एवं चेत् वेदार्थः कः, वेदस्य मुख्यार्थः कः इत्यपि विचारं कुर्वन्ति। वेदस्य अर्थः कः, वेदात् किं प्रयोजनं भवति इति अर्थो विधेयो रैवस्तु प्रयोजननिवृत्तिषु इति वर्तते। अतः प्रयोजनं किम् इत्यपि जनाः विचारं कर्तुं प्रवर्तन्ते। एवञ्च कथमपि वेदवाक्यं श्रुत्वा तत्फलमनुभूय पुनः पुनः वेदस्य अर्थः कः, वेदानां तात्पर्यं कुत्र वर्तते इत्यस्मिन् विषये उत्सुकाः भवन्तः जनाः वेदार्थविचारे निमग्नाः भविष्यन्ति इत्यर्थः। ननु कर्मणां कारीरिप्रभृतीनां वृष्ट्यादिफलानि श्रूयन्ते। एवञ्च तत्र तानि फलानि श्रूयन्ते वा न वा? श्रूयन्ते। कर्मणां कारीरिप्रभृतीनां वृष्ट्यादिफलानि श्रूयन्ते। ज्ञानाङ्गचित्तशुद्धिफलकत्वं कथं श्रद्धधीमहि इति चेत् तत्र तदेव उच्यते। तत्र भाष्ये एतदुक्तं। किमुक्तं भाष्ये इति चेत् ये वृष्ट्यादिफलानि श्रूयन्ते तत् कुतः उच्यते इति चेत् तत्र रुचि उत्पादनार्थम् इति उक्तम्। अनन्तरं बहूनां कर्मणां करणेन किम् अन्यत् फलं भवति वा न वा? भवति। लौकिकं फलमपि भवति, अलौकिकमपि फलं भवति। तत्फलं किम् इति चेत् मया तद्दिने एव उक्तम्, अन्तःकरणशुद्धिः। यदा अन्तःकरणं शुद्धं भवति तदानीं ज्ञानं प्राप्तुम् अस्माभिः प्रयत्नः क्रियते। एवञ्च यदा यस्य पुरुषस्य ज्ञानप्राप्त्युपायः अन्विषति, गवेषयति, यः पुरुषः ज्ञानं कथमुपलभ्यते इति यः पुरुषः तत्र प्रवृत्तिं करोति, ज्ञानम् उपलब्धुं प्रयत्नं यः करोति तस्य अन्तःकरणं किञ्चिदिव शुद्धं वर्तते इत्यर्थः। अतः शुद्धे अन्तःकरणे ज्ञानार्थं विचारः प्रवर्तते, अन्यथा न प्रवर्तते। तदेव उच्यते। अतः कार्यवृत्त्यादिफलानि श्रूयन्ते ज्ञानाङ्गचित्तशुद्धिफलकत्वं ज्ञानाङ्गचित्तशुद्धिफलकत्वं जायते इति मया उक्तम्। तत् कथम्? चित्तशुद्धिः तत्र कर्माचरणेन, तीर्थयात्रा अटनेन, उपवासादिव्रतानाम् आचरणेन च चित्तशुद्धिः कथं भवति इति उच्यते। तत्र कथं श्रद्धधीमहि, तत्र श्रद्धा कथम् अस्माकम् उत्पद्यते इति चेत् तत्र कामितस्यैव इति। स्वर्गकामो यजेत इत्यादौ कामित एव स्वर्गादिः। अस्माभिः कामितः स्वर्गादिः, स्वर्गं फलम् उपलभ्यते इति दृष्ट्वा एव अस्माभिः तत्र प्रवृत्तिः कृता। अतः स्वर्गादिः फलत्वेन प्रतीतः न तु अकामितः इत्यर्थः। अकामितः न, कामित एव। अतः असौ वृष्ट्यादिरपि अस्माभिः कामितः एव, तदेव उच्यते। परन्तु भाष्ये तत् स्फुटतया उक्तं। तत्र वृष्ट्यादिफलदृष्ट्या तेषु अभिजातरुचेः तदर्थान् विचारयतः पुनः उत्तरत्र उच्यते। नित्यानित्यवस्तु विवेकिनः ब्रह्मतृष्णा अनन्तरं किं भवति? स्वर्गादिफलम् उपलभ्यते। किञ्चिदिव पूर्वं गच्छामि। स्वर्गादिफलम् उपलभ्यते। कारीर्याय चेत् वृष्टिकामः इत्यनेन वृष्टिरूपफलम् अस्माकम् उपलभ्यते। अनन्तरं किं भवति? एवं लौकिकफलम् उपलभ्य तस्य भोगानन्तरं तस्य भोगकाले पुनः पुनः मध्ये मध्ये संसारदशायां कष्टानि अस्माभिरनुभूयन्ते। तदानीं यः वेदमनुसृत्य, वेदं स्वीकृत्य, वेदमधीत्य तत्कर्म करोति स एव पुनः पुनः वारं वारं चिन्तयति, ओहो इदं नित्यं जगति, इदमनित्यम्,
इति नित्यानित्य वस्तु विवेकः तस्य पुरुषस्य जायते। स्वर्गफलम् अनुभूतं तेन येन केनापि क्षीणे पुण्ये मर्त्युलोकं विशन्ति, पुनः मर्त्युलोकं प्रत्यागतः स एव जीवः। अतः ओहो एवं चेत् स्वर्गरूपं फलम् अशाश्वतं वर्तते। मम नित्यं फलम् अवाश्यकम्। नित्यं फलं किं? मोक्षः। तदर्थं किं करणीयम् इति विचारणार्थं प्रवृत्तिं करोति। एवं यद्यत् वैषयिकं सुखं वर्तते जगति तत्सर्वम् अनुभूय तदनुभवकाले तदनुभवानन्तरं वा पुनः पुनः दुःखमेव सः अनुभवति। अतः जगति नित्यं किम् अनित्यं किम्, नित्यफलं किम् अनित्यफलं किम् इत्येतत् सर्वं विचार्य नित्यानित्यवस्तु विवेकिनः, नित्यानित्यवस्तूनः विवेको नाम ज्ञानमित्यर्थः। ज्ञानं सम्पाद्य सः पुरुषः ब्रह्मतृष्णा जगद्वैतृष्ण्यञ्च स्यात्। एवञ्च ब्रह्मविषयक इच्छा तस्य जायते। ओ ब्रह्मज्ञानं मया कथमपि सम्पादनीयम्, यतः यज्ञादिज्ञानं सम्पादितं यज्ञादि अनुष्ठितं च स्वर्गादिफलम् उपप्राप्तं मया प्राप्तं, परन्तु तदनुभूय पुनः संसारे अहं पतामि, पुनः संसारे एव अहं वर्ते। अतः एतत् सर्वम् अनित्यफलम्। मोक्षः इति तत्र वेदे एव उक्तं वर्तते। वेदार्थम् अहं विचारितवान्। एवञ्च यदा ब्रह्मज्ञानं भवति तदा मोक्षो भवति। विष्णुः प्रसादः भवति, प्रसादेन मोक्षोऽपि भवति। एवञ्च नित्यं फलं भवति मोक्षः। तदर्थं मया यत्नः करणीयः इति तत्र ब्रह्मतृष्णा भवति, जगद्वैतृष्ण्यञ्च स्यात्, जगति वैराग्यञ्च तस्य पुरुषस्य भवति इति सिद्धं सर्वेषां तेषां ब्रह्मपरत्वम्। अतः तादृशवाक्यानां ब्रह्मपरत्वं कथं वक्तुं शक्यते? कार्येत वृष्टिकामः इत्यादि वाक्यानाम् इत्यस्य एवं क्रमेण ब्रह्मपरत्वं तेषामपि वाक्यानां परम्परया वक्तुं शक्यते इति उक्तम्। अनन्तरम् उच्यते अन्तःकरणशुद्धिर्भवति इति उक्तम्। अन्तःकरणशुद्धिः कथं भवति इति चेत् कामितस्यैव वृष्ट्यादेः फलत्वेन प्रतीतेः अकामितः असौ न स्यात्। अतः असौ अकामितः न स्यात्। कामविहीनः कदापि न भवति। यदि कामितः सन् स्वर्गादिफलं प्राप्नोति, अन्यत् बहुकर्म क्रियते, तत्र कामं विहाय कर्म करोति, तस्य फलं किं भवति? तदेव उच्यते। अतः अकामितः असौ न स्यात्। कामविहीनः सः कदापि भवितुं नार्हत्येव। सर्वदा कामं स्वीकृत्यैव प्रवृत्तिं सः कुर्यात्। परन्तु मीमांसाशास्त्रे एतदुच्यते, नित्यं कर्म इति यद्वर्तते तस्य कर्मणः करणेन विशेषरूपेण फलं न भवति। प्रत्यवाय परिहारार्थं सन्ध्यावन्दनादिकं कर्म क्रियते इति तैरुच्यते, तथा नास्ति। एवञ्च नित्यकर्मकरणेन च अस्माकं किं भवति? अन्तःकरणशुद्धिर्भवति। अतः तत्रापि फलं वक्तव्यम्। निष्फलं कर्म किमपि यः करोपि न करोति, अतः न कुर्यात् निष्फलं कर्म इति वेदः एव वदति किल। अतः निष्फलत्वं कथं वक्तुं शक्यते? निष्फलत्वं नास्ति। अतः अपि च यः निष्कामरूपेण कर्म करोति तत्र ज्ञानोदयार्थ बुद्धिशुद्धिरेव तस्य भवेत्। तत्र ज्ञानसम्पादनार्थम् अन्तःकरणस्य शुद्धिरावश्यकी वर्तते। अतः सा शुद्धिः अनेन कर्मणा अन्तःकरणस्य शुद्धिः तस्य भवत्येव इत्युच्यते। तमेदम् इत्यादेरपि इत्यादेः इति ब्रह्माङ्गभूतदेवतार्चनं खलु ब्रह्मार्चनमेव, तदेव उच्यते। तमेदं वेदानुवचनेन इति तत्र उक्तं। पूर्वमेव तद्वाक्यम् अस्माभिः श्रुतं वर्तते। अत्रैव तस्य
तस्य वाक्यस्य वाक्यमपि अत्रैव लिखितं वर्तते। तमेतं वेदानुवचनेन ब्राह्मणाः विविदशन्ति इति वर्तते। साक्षात् श्रीकृष्णं विष्णुम् एव वेदानुवचनेन ब्राह्मणाः विविदिशन्ति इति वर्तते। तमेतम् इत्यादिपि तत्र वेदाङ्गभूतदेवतार्चनं ब्रह्माङ्गभूतदेवतार्चनं खलु ब्रह्मार्चनमेव। एवञ्च वेद यज्ञाङ्गभूत अथवा तत्र ब्रह्माङ्गभूतदेवतार्चनं न यज्ञाङ्गभूतदेवतार्चनं कुतः क्रियते? एवञ्च देवतार्चनं खलु ब्रह्मार्चनमेव, तत्फलं तु चित्तशुद्धिरेव भवति इति अन्यत् प्राग्वत्। अतः प्राग्वत् एतत् सर्वम् अतः वेदवेद्यत्वं भगवतः वक्तव्यम् इत्यत्र तात्पर्यम् इत्युच्यते। तदेव टीकायां प्रपञ्चितं। पुनः तत्र श्रद्धदीः चेत् तत्र कामितस्य इति स्वर्गकामो यजेदित्यादौ कामित एव स्वर्गादिः फलत्वेन प्रतीतः न तु अकामितः इत्यर्थः। असौ वृष्ट्यादिः तत्र अपरां संगतिं दर्शयति ब्रह्माङ्गे इति तदेव उक्तं संगतिः। चिदचित् शक्त्युपेतं खलु ब्रह्मा। ब्रह्म इत्यस्य चिच्छक्ति अचिच्छक्ति उपेतं खलु ब्रह्म। तच्छक्तिभूता इन्द्रादयः तत्र तदेव उच्यते। तच्छक्तिभूताः इन्द्रादयः देवताः तदङ्गबुद्ध्या युज्यन्ते। तच्छक्तिभूताः इन्द्रादयः अर्थात् भगवत्शक्तिं प्राप्य एव इन्द्रादयः वृष्ट्यादिकं दास्यन्ति इति ज्ञायते। इन्द्रादयः देवाः भवन्ति, इन्द्रादीनाम् अधिपतिर्भवति साक्षात् विष्णुः। अतः तदेव उच्यते तच्छक्तिभूताः अर्थात् तस्मात् शक्तिभूताः इत्यर्थः। तच्छक्तिभूता इत्यस्य तस्य शक्तिभूताः इति नार्थः। तस्मात् शक्तिम् अनुप्राप्ताः इन्द्रादयः देवताः तदङ्गबुद्ध्या युज्यन्ते। ओ एते इन्द्रादयः भगवदनुचराः वर्तन्ते इति बुद्ध्या इन्द्रादीनां यज्ञादिप्रसङ्गे इन्द्रादयः अर्चिताः भवन्ति। एवञ्च परम्परया ब्रह्मार्चनमेव तद्यजनम्। तत्रैव तत्र पर्यवसानं सम्पन्नम्। तेन किं भवति अस्माकम्? एवञ्च परम्परया विष्णोः अर्चनम् अस्माभिः क्रियते। अतः अस्माकं चित्तशुद्धिर्भवति। तेन चित्तं शुध्यति, न तु फलान्तरं तत्स्पृहा विरहात्। अतः फलान्तरं न भवति, किन्तु भगवत्स्पृहा एव वर्तते। तदेव उच्यते तत्स्पृहा विरहात्। फलान्तरस्पृहा नास्ति। तत्र बहूनि कर्माणि अस्माभिः क्रियन्ते, तत्र फलं न श्रूयते, अथापि अस्माभिः क्रियते। तत्र फलान्तराभावात् चित्तशुद्धिरेव अस्माकं जायते। तर्हि फलश्रवणं कथं सङ्गतं? तत्राह अन्यत् प्राग्वत् इति तदेव उच्यते। फलं तत्र श्रुतं किल कारीर्याय चेत् वृष्टिकामः इति। वृष्टिरूपफलं तत्र श्रुतं किल चेत् तत्र फलश्रवणं कथं सङ्गतं स्यात्? फलाभावे अन्तःकरणशुद्धिः एव फलं भवति इति वक्तुं शक्यते। फलं श्रूयते किल इति चेत् तत्राह अन्यत् प्राग्वत् इति। अर्थात् रुच्युत्पादनार्थं तत् इति। तत्र रुचि उत्पादनार्थं कारीर्या यजेत वृष्टिकामः पशुकामः पशुना यजेत इत्यादीनि वाक्यानि उपलभ्यन्ते। अनन्तरं पुनः देवतार्चनं तत्र उच्यते। तत्सर्वमपि सः करोति। तत्र फलं श्रूयते वा? न श्रूयते। विना फलमपि कार्यं कर्तुं प्रवृत्तो भवति मनुष्यः। अनन्तरं तस्य अन्तःकरणस्य शुद्धिर्भवति। शुद्धे अन्तःकरणे भगवद्ज्ञानं सम्पादयितुम् इच्छा जायते। अनया इच्छया इच्छति, अनन्तरं प्रयत्नं करोति। जानाति, इच्छति, यतते इति वर्तते। अतः प्रथमतः जानाति, ज्ञानं सञ्जातं तस्य, अनन्तरम् इच्छति, इच्छा समुत्पन्ना, अनन्तरं यतते, तत्र प्रवृत्तिं करोति इति। तत्र अन्तःकरणशुद्धिद्वारा
ब्रह्मज्ञानं सम्पादयितुं सः प्रवृत्तो भवति इति एतत् सर्वम् अत्रैव अस्मिन् सूत्रे स्फुटीकृतम्। हरये नमः। श्रीकृष्णार्पणमस्तु।